सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिम् विश्वतो कृत्वा अत्यधिष्ठद्दशाङ्गुलम् पुरुष एवेदगुम् सर्वम् यद्भूतम् यश्च भव्यम् उतामृतत्वशेषानः यदन्नेनातिरोहते एतावानस्य महिमा। अतो छायागोश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्य अमृतम् दिवे त्रिपादोर्ध्ववधैः पुरुषः पादोऽस्येह भवात्मनः ततो विश्वन्यक्रामतो सहसनासने अभि तस्माद्विराडजायत विराजो अधिपुरुषः स जातो अश्चरिश्चत पश्चाद्भूमिः।